श्रीमदखिलमहीमण्डलमण्डनधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नाथमुखबोधनिधिवीथिगुणसाभरणसत्त्वनिधि तत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्ण गुणवशं वद परमपुरुषकृपापूरविभ्रमदतुङ्गशृङ्गगलद्गगनगङ्गासमालिङ्गितस्य सीमातिकगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामायतवनसीमा परिवृतविशङ्कटतटनिरन्तरविजृम्भितभक्तिरसनिर्झरानन्तार्याहार्यप्रस्रवण धारापूरविभ्रमदसलिलभरभरितमहातटाकमण्डलस्य।